किरण भक्त श्री किरणसिन्धुभक्तवत्सलं नन्दनात्रिसोनो माल्या श्रीगुरुं दन्तमाल्या देव वृन्ददेववन्दितं वन्दयामि नारसिंह सरस्वतीश पाहि मां वन्दयामि न सिंह सरस्वतीश पाश अंधकार मोहपाश दूर दूरभास्करम् आयताक्ष पाहि पाही, श्रिया वृंद सेव्यभक्तवृन्दवरद भूयो भूयो नमाम्यहम् वन्दयामि नारसिंह सरस्वतिश पाहि मा वन्दयामि नारसिंह सरस्वतिश पाहि मा चित्तजारि वर्गषट्कमत्तवरणाङ्कुशम् तत्त्वसारशोभितात्वदत्तश्रियवल्लभम् उत्तमावतारभूतकर्तृभक्तवत्सलं वन्दयामि नारसिंह सरस्वतिश पाहि मां वन्दयामि नारसिंह सरस्वतिश पाहि मा व्योम वायुतेज आपभूमिकर्तृमीश्वरं कामक्रोधमोहरहित सोम सूर्यलोचनं कामितार्थदातृभक्तकामधेनु श्रीगुरुं वन्दयामि नारसिंह सरस्वतिश पाहि मां वन्दयामि नारसिंह सरस्वतीश पाहि माम् आयताक्ष आयतक्षकुण्डलेन्दु तेजसं चण्डदुरितखण्डनार्तदण्डधारि श्रीगुरुं मण्डलिकमौलिमाताण्डभासिताननं वन्दयामि नारसिंह सरस्वतीश पाहि मां वन्दयामि नारसिंह सरस्वतीश पाहि मा वेदशास्त्रसुत्यपादमादिमूर्ति श्रीगुरुं नादबिन्दुकालातीतकल्पपादसेव्ययं सेव्यभक्तवृन्दवरद भूयो भूयो नमाम्यहं वन्दयामि नारसिंह सरस्वतीश पाहि मां वन्दयामि नारसिंह सरस्वतीश पाहि माम् अष्टयोग तत्त्वनिष्टतुष्टज्ञानवारिधिं कृष्णवेणीतीरवास पञ्चनदीसङ्गमं कष्टदैन्यदूरभक्ततुष्टकाम्यदायकं वन्दयामि नारसिंह सरस्वतिश पाहि मा वन्दयामि नारसिंह सरस्वतिश पाहि नारसिंहसरस्वतीशनामम् अष्टमौक्तिकं हारकृत्य शारदेन गङ्गाधराक्य स्वात्मजं धारुणीकदेवदीक्ष गुरुमूर्तितोषकं प्रार्थयामि दत्तदेव सद्गुरुं सदा विभुं प्रार्थयामि दत्तदेव सद्गुरुं सदा विभुम् नार सिंह सरस्वतीश अष्टम च पटे घोर संसार सिंधुताख्य साधन सारदीर्घ आयुरारोग्यदी समुवर्ग काम्य लाभा पटे चारुवर्ग काम्यामे पटे इति श्रीसद्गुरुचरितामृते श्रीनरसिंहसरस्वत्युपाख्याने सिद्धनामधारकगार्घ्यगोत्रोत्पन्नकविनरहरिकृतश्रीनरसिंहसरस्वतीस्वामी अष्टकं सम्पूर्णम्